अनन्तैत्रयन्दैः अणुविहितहेशाहलहलं हदादेशावद्यं हयवदनमीडे महिममः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो प्रचोदयात् स्वाहा हयग्रीवाय इदं समारस्साम्नां प्रतिपदपुरुषां नामयजुषां लयप्रत्यूहानां लहरिविदर्पोधजलदेः कथादर्पक्षुभ्यत् कथककुलकोलाहलभवम् हरत्वन्दर्ध्वान्दं हयवदन हेशाहलहलः ॐ वागीश्वराय विद्महे हयवदनाय धीमहि तन्नो प्रचोदयात् स्वाहा हयग्रीवाय इदं राजे सन्ध्या काञ्चिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातुमेवादिभक्त्राः वागीसाख्या वासुदेवस्य मूर्तिः ॐ वागीश्वराय विद्महे हयवदनाय धीमहि तन्नो हयग्रीव प्रचोदयात् स्वाहा हयग्रीवाय विशुद्धविज्ञानगणस्वरूपं विज्ञानविश्रारणबद्धदीक्षं दयानिधिं देहमृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये ॐ वागीश्वराय विद्महे हयवदनाय धीमहि तन्नो हयग्रीव प्रचोदयात् स्वाहा हयग्रीवाय इदं अपौरुषेयैरविवाक्प्रपञ्चैः अत्याविदे भूतिमष्टवारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यदो नाथकटाक्षणीयः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी यासादयोऽपि व्यपदेस्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं दो भविष्यन्नियतं विरिञ्चो वाचां निधे वञ्चितभागधेयः दैत्यावनीतान्दयेव भूयोऽपि अध्यापयिष्योन्निगमान्न चेत्त्व ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं कर्कडूलां यवधूय सत्त्वे बृहस्पतिं वर्तयते यसत्त्वं तेनेव देवत्रिदशेश्वराणाम् अस्पृष्टडोलायतमाधिराज्य ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं अष्टोषविद्धार्जितसप्तदन्तोः आदस्थिवान् मन्त्रमयं शरीरम् अखण्डसारे हविषां प्रदानैः आप्यायनं योमसदां विधत्से ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं यन्मूलमेतत् प्रतिपादितत्वं यामूलमान्मायमहात्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षरामक्षरमातृकान्ते वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं व्यात्कृतात् व्याकृतमानसि त्वं नामानि रूपाणि च यानि पूर्वं संशन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां तदुपज्ञवाचः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं धेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधा प्रसूतिं विपश्चदश्चेदसि भावयन्तो वेलामुदारामिव दुग्धसिन्धोः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंस प्रचोदयात् स्वाहा हयग्रीवाय इदं मनोगतं पश्यति यस्य दात्वा
मनीषिणां मानसराजहंसं स्वयं पुरो भावविवादभाजः किं कुर्वते तस्य गिरो यथार्ह ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो अपेक्षणार्थं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाजां प्रवाहै अनिवारितैस्ते मन्दाकिनीं वन्दयितुं क्षमन्ते ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्या पुलकानुबन्धम् अलक्ष्यते क्वापि निरूढमूलम् अङ्गेष्विवानन्दधुमङ्कुरन्त ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो स्वामिन् प्रतीचा हृदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णां परिवाहयन्ति ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो वैरानुभावात् त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ चरन्ति मायां वैहारिकीं मोहनविञ्चिकान्ते ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदं प्राङ्निर्मितानां तपसां विभागात् प्रत्यग्रनिःश्रेयस सम्पदो मे समेधिशीरं स्तव पादपद्मे सङ्कल्पचिन्तामणय प्रणामः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदं विलुप्तमूर्धन्यलिविक्रमाणां सुरेन्द्रचूडावदलालितानां वदङ्घ्रिराजीवरजक्कणानां भूयान् प्रसादो मयि नाथ भूयात् ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो स्फुरन्नोपरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गाम् पदद्वयिन्ते परिचिन्वहेन्तः प्रबोधरादेव विभात सन्ध्या ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो किङ्करालङ्करणोचितानां त्वयेव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदं सञ्चिन्तयामि प्रतिपादशस्तान् सन्धोक्षयन्तं प्रथमय प्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रावधुरं करन्ते ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयं ज्ञानामृतो दाञ्जनलालसानां लीलाघटी यन्त्रमिवाश्रितानाम् ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो प्रबोधसिन्धोररुणे प्रकाशैः प्रबालसङ्घातमिवोद्वहन्त विभावये देवनपुस्तकन्ते वामं करं दक्षिणमाश्रितानाम् ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो त्वां द्विभित्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुतः
नवश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घणे चन्द्रमिव स्फुरन्त ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो विशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनु ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो विदेशविद्वारिदेषु नाथ विदग्धगोष्ठीतमराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो चिन्तयन् त्वन्पयदां प्रपन्नः त्वावत्कुरणं शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवाद हवबद्धशूरः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो नानाविधानामददिक्कलानां रजावितीर्थेषु कृतावतारः ध्रुवन्तमानादपरिग्रहाय नवं नवं पात्रमहं दयायाः ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो कम्पनीयान्यपनीतिभेदैः अलङ्कृषीरन् हृदयं मदीय शङ्काकलङ्कापकमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो व्याख्यामुद्रां करसरदिजैः पुस्तकाशङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैः अंशविप्लावयन्वा आविर्भूयात् अनघमहिमा मानसे वागधीशः ईश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् स्वाहा हयग्रीवाय इदो व्याख्यामुद्रां करसरसिजैः पुस्तकाशङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीर्